सावन के महीने में यह गणेश मंत्र सुनते ही आपके पास इतना धन दौलत आएगा कि आपका पड़ोसी परेशान हो जाएगा, क्योंकि यह मंत्र भगवान गणेश का वह चमत्कारी मंत्र है जो न केवल विघ्नों को हरता है बल्कि अचानक धन दौलत का ऐसा तूफान खड़ा कर देता है जिसकी चमक से पड़ोसी खुद परेशान हो जाते हैं। जब आप यह मंत्र सुनते हैं तो आपके आंगन में स्वयं माता लक्ष्मी विराजमान हो जाती हैं और घर का कोना कोना सोने जैसी समृद्धि से भर देती हैं। भक्तों, आपका पड़ोसी परेशान इसलिए होते हैं क्योंकि उन्हें समझ ही नहीं आता है कि आखिर आपने ऐसा क्या कर दिया जो अचानक आपकी किस्मत तुरंत पलट गई। जहां कल तक आप एक साधारण जीवन जी रहे थे, वहीं आज आपके पास नया मकान, नई गाड़ी, हर तरफ ऐश्वर्य और हर दिन सफलता की कहानियां सुनाई देने लगती है। अगर आप भी लंबे समय से संघर्ष कर रहे हैं लेकिन आपके पास धन नहीं टिकता है, तो सावन के इस पावन महीने में यह गणेश मंत्र आपके सभी सपनों को पूरा कर सकता है। भक्तों, बस आप श्रद्धा से भगवान गणेश जी का स्मरण करते हुए इस मंत्र उच्चारण पाठ को संख्या के अनुसार पूरा 108 बार सुने, क्योंकि सावन में की गई गणेश जी की साधना का प्रभाव 1000 गुना बढ़ जाता है। आप भी सच्चे मन से पूरा श्रवण करें और भगवान गणेश की कृपा तुरंत प्राप्त करें। भक्तों, गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धि विनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धन समृद्धि प्रदायकः स्मरणात् लभते भक्तः लक्ष्मी संपत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधन प्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धि विनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धन समृद्धि प्रदायकः स्मरणात् लभते भक्तः लक्ष्मी संपत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधन प्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धि विनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धन समृद्धि प्रदायकः स्मरणात् लभते भक्तः लक्ष्मी संपत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधन प्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धि विनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धन समृद्धि प्रदायकः स्मरणात् लभते भक्तः लक्ष्मी संपत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधन प्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धि विनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धन समृद्धि प्रदायकः स्मरणात् लभते भक्तः लक्ष्मी संपत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधन प्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धि विनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धन समृद्धि प्रदायकः स्मरणात् लभते भक्तः लक्ष्मी संपत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधन प्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धि विनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धन समृद्धि प्रदायकः स्मरणात् लभते भक्तः लक्ष्मी संपत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधन प्रदाय स्वाहा।
गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा।
गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा।
गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा।
गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा।
गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा।
गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा।
गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा।
गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा।
गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा।
गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा। गजवक्त्रः महाशक्तेः वक्रतुण्डः दयानिधिः सिद्धिविनायकः देवः सर्वसौभाग्यकारकः विघ्नहर्ता तथैवायं धनसमृद्धिप्रदायकः स्मरणात् लभते भक्तः लक्ष्मी सम्पत् समृद्धिम्। ॐ श्रीं ह्रीं क्लीं गजाननाय महाधनप्रदाय स्वाहा।
अगर आप चाहते हैं कि भगवान गणेश की कृपा आपके ऊपर हमेशा बनी रहे तो आप सही कर्म करते रहें और इस मंत्र पाठ को 11 से 21 दिन तक नित्य दिन एक बार पूरा जरूर सुनें। मंत्र को लाइक करें, शेयर करें और चैनल को सब्सक्राइब करके इस दरबार की घंटी को अपने जीवन में एक बार जरूर बजाएं। धैर्य रखें, आपकी सभी मनोकामनाओं की पूर्ति भगवान गणेश बहुत ही तीव्र गति से करेंगे भक्तों।